ओ, श्री परमात्मने नमः नम वसुदेवुत कंसचाणमर्दनम देवकी पर श्रीकृष्ण वंदे जगदुरु अथ श्री श्रीभगवाच अनाश्रिता कर्मफल कार्य कर्म, कर्म करोति यहा ससंन्यासी च योगी च न निरग्निर्न चाक्रियः यं संन्यासमिति प्राहुर्योगं तं पाण्डव न ह्यसंन्यास्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव

बन्धुरात्मा आत्मनस्तस्य येनात्मैवात्मनाजितः अनात्मनस्तु शत्रुत्वे वर्ते तात्मैवशत्रुवत जीतात्मनः प्रशांतस्य परमात्मा शमाहितः शीतोष्ण सुखदुक्खेषु तथा मानअपमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्तै इत्युच्यते योगी समलोष्टास्मकाश्चनः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्तै इत्युच्यते योगी समलोष्टास्मकाञ्चनः सुहृन्मित्रार्युदासीनम् अध्यस्तद्वेस्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगे युञ्जेत सततम् आत्मानं रहसि स्थितः एकाकीयतचित्तात्मा निराशीरपुरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचन् नात्यु चैनाजनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् युञ्ज्याद्योगमात्मविशुद्धये तत्रैकाग्रं मनं मनः कृत्वा यत उपविश्यासनो युञ्ज्याद्द्योगमात्मविशु विशुद्धये शमं कायशिरोग्रीवं धारयन्न चलन् स्थिरः सम्प्रेक्ष्य नाशिकाग्रं च नाशिकाग्रं स्वं दिशश्चानवलोकलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारिव्रते स्थितः मनःसंयम्य मच्चित्तो मत युक्तासीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानशः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्न नात्यस्नतस्तु योगोऽस्ति नचैकान्तमनस्नतः ना न चास् न स्वप्नशीलस्य जागृतो नैव चार्जुन नात्यस्नतस्तु योगोऽस्ति न ना चैकान्तमनस्नतः न चास्ति स्वप्नयोगी स्वप्नशीलस्य जाग्रतो नै वचार जुना युक्ता हार विहार हस्या युक्तचेष्टस चकरमशु युक्तशोपना वबोध योगो भवति दुःखा यदा विनिमयम् यदा विनिमयं चित्तमात्मन्नेवावतिष्ठते निःस्पृहा सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो निङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जुतो योगमात्मनः यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तद्बुद्धिग्राह्यमतेन्द्रियं वेत्यत्र नचा, न च न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चा परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते संविद्याद्दुःखसंयोगवियोगं योगसङ्गितं स निश्चयेन योक्तव्यो योगो निर्वीणचेतशा सङ्कल्पप्रभवान् सं, कामान् त्यक्त्वा शर्वान् शेषितः मनशैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैर् शनैः शनैर्मेदद्बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् शनैः समैरुपनमेद्बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत् प्रशांत मनशं येनम् योगिनं सुखमुत्तमम् उपयति शांत रजशं ब्रह्मभूतं कलमशं यञ्जन्नेव योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शं मत्तयन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि एक शते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि सचमे न प्रणश्यति सर्वभूतस्थितं यो मां भजते सर्वथा वर्तमानोपि शयोगी मय वर्तते आत्मोपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं सयोगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्ता शाम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिरां चञ्चलं हि मनः कृष्णप्रमाथी बलवदृढम् तस्याहं निग्रहं मन्ये वायोरिव श्रीभगवानुवाच श्रीभगवानुवाचयं महाबाहो मनोदुर्निर् दुर्निग्रहञ्चलम् असंशयं महाबाहो मनोदुर्निग्रहं चलम् अभ्यासेन तु कौन्तेयवैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मति वश्यात्मना तो यतता शक्यो वाप्तुमुपायत अर्जुनवाच अयति श्रद्धयोपे तो योगाचलित मनस अप्राप्य योग संसिद्धि काम गति कृष्ण गक्षति कच्चिन्नोभय विभ्रष्ट छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणस्पति पथि एतन्मे संशयं कृष्ण क्षेत्तुमरहस्य शेषतः तुदन्यः संशयस्यास्य क्षेत्ताना ह्युपपद्यते श्री भगवान् उवाच पार्थ नैना मुत्र विनाशस्त विदे निक कल्याणकृत कशि दुर्गति तात गतिप्यपुण लोकानुषिवा शाश्वती समा सुचीना श्रीमता गेहे योग भिजायते अथवा योगिना मेव खुले भवत धीमता एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यत् चाततो भूयः संसिद्धो कुरु नन्दनं नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रहमातिवर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धि संशुद्धि अनेक अनेकजन्म संद्धस्तो याति तपस्विभ्योधिको योगी ज्ञाभ्योपी मत कर्मिभ्याधिकको योगी तस्मागी भवान योगिनांपि सर्वेषां मद्गतेनांतरात्मना श्रद्धावान् भजते यो मां शमे युक्त तमो मतः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगोनां षष्ठो अध्यायः ओम श्रीकृष्णार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः